व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकर्जुरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधेशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः वर्षद्वयं यावत् अयं भाष्यव्याख्यानक्रमः प्रचलति। तेन पंचमाध्यायपर्यन्तं महाभाष्यस्य व्याख्यानं सम्पूर्णं जातम्। अद्यतः षष्ठाध्यायस्य प्रारम्भः भवति। षष्ठाध्याये तावत् यानि सूत्राणि सन्ति तेषां स्वरूपमपि एकविधं न वर्तते, अपितु बहुविधं वर्तते एतस्य अध्यायस्य सूत्राणां स्वरूपम्। पूर्वं षष्ठाध्यायस्य द्वितीयप्रकरणस्य आरम्भः भवति, यस्य प्रथमं सूत्रं वर्तते एकाचेद्वे प्रथमस्य। एतस्य अनन्तरं तावत् यदा द्वितीयविषये विचारः पूर्णः भवति तदा सम्प्रसारणप्रकरणं वर्तते। सम्प्रसारणं भवति। सम्प्रसारणप्रकरणस्य प्रथमं सूत्रं शङ्खः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रं वर्तते। एतस्य अनन्तरं तावत् आत्मप्रकरणं वर्तते, यस्य आदिमं सूत्रम् आदे च उपदेशे सिति इति वर्तते। अनन्तरम् अमागमप्रकरणं, प्रकृत्यादेशप्रकरणं, लोपप्रकरणं, तुगागमप्रकरणम्, अनन्तरं संहितायाम् इति अधिकारसूत्रं वर्तते। एतस्य अधिकारेपि यद्यपि एतस्य अधिकारे अनेकानि सूत्राणि सन्धिकार्यं विदधति, अत्रापि तावत् एकः पूर्वपरयोः इति सूत्रं तत्र पूर्वपरयोः स्थाने एकादेशस्य विषये चिन्तनं करोति। अनन्तरम् अत्रापि सन्धौ अपि तावत् अत्र गुणसन्धिः, वृद्धिसन्धिः, पररूपसन्धिः, सवर्णदीर्घसन्धिः, पूर्वसवर्णदीर्घसन्धिः, पूर्वरूपसन्धिः, एवमेव उत्वसन्धिः, प्रकृतिभावसन्धिः, एवं तावत् सन्धिप्रकरणस्य अनेकानि सूत्राणि कथितानि वर्तन्ते। अनन्तरम् अत्र सुलोपसन्धि विषये यथा एतत्तदो सुलोपो वर्णे समासे हलि इत्यादि सूत्राणि सन्ति। अनन्तरम् अत्र सुट्कात् पूर्वः इत्यधिकारसूत्रं वर्तते। अत्रैव कानिचित् परिभाषासूत्राणि अपि सन्ति, यथा अनुदात्तं पदमेकवरजम् इति सूत्रम्।
अनन्तरं तत्र उदात्तादि विधायकानि सूत्राणि बहूनि सन्ति येषां तत्र विचारः सम्यक्तया वर्तते। तत्र धातुस्वराणां प्रत्ययस्वराणाम् एवमेव तत्र प्रातिपदिकस्वराणाम् अपि चिन्तनं वर्तते। अत्रैव तावत् समासस्वराणां तावत् सम्यक् विवेचनमस्ति। कुत्र कथं तत्र समासे भवति एतद्विषये चिन्तनमस्ति। अनन्तरम् अत्र उत्तरपदादिः इत्यस्य अधिकारः वर्तते। उत्तरपदादिः इत्यस्य अधिकारे उत्तरपदस्य आदिः उदात्तः भवति, तस्यापि तथैव चिन्तनमस्ति अत्र। तो एवम् अत्र एतस्मिन् प्रकरणे तावत् यानि सूत्राणि सन्ति तानि तावत् अत्र केवलं स्वरविधानं कुर्वन्ति। अग्रे तावत् सूत्रं वर्तते षष्ठाध्यायस्य तृतीयपादे अलगुत्तरपदे। यच्च सूत्रम् अलुक् विषये चिन्तयति कथम् अलुक् भवति, यथा पंचम्या स्तोकादिभ्यः इत्यादि स्तोकान् मुक्ताः इत्यादि रूपेण तत्र प्रयोगाः वर्तन्ते। काशिकादिग्रन्थेषु तेषां स्वरूपम् अस्ति। अनन्तरम् आनङ् इति विषये चिन्तनमस्ति। तद् आनङ् ऋतौ द्वन्द्वे इत्यादि सूत्रं वर्तते। पश्चात् तत्र पुंवद्भाव विषये सूत्राणि सन्ति। स्त्रियः पुंवद्भाषेत् पुष्कादनों समानाधिकरणे प्रिया समानाधिकरणे स्त्रियः मपूर्णे प्रियादिशि इत्यादि सूत्रम्। अनन्तरम् उत्तरपदे विषये ह्रस्व विषये वर्तते। उत्तरपदे विषये आत्मविषये प्रकृत्यादेश विषये एतादृशं चिन्तनम् अत्र सहस्र स्वभाव विषये अपि आदेश विषये कुत्व विषये अत्रैव तावत् यस्य उल्लेखः सर्वत्र प्राप्यते प्रशोदरादीन यथोपदिष्टं तस्य अपि उल्लेखः अत्र वर्तते। संहितायाम् इति अपरं सूत्रमपि वर्तते, अधिकारसूत्रम्। संहितायाम् इति सूत्रद्वयम् इति ज्ञातव्यं वर्तते। एकं तावत् संहितायाम् इति सूत्रं यद् वर्तते तत् सूत्रं तावत् षष्ठाध्यायस्य प्रथमपादे अत्र 170तमं सूत्रमस्ति। किन्तु द्वितीयं यत् संहितायाम् इति सूत्रं वर्तते तत् सूत्रं तावत् तृतीयपादे 14,100तमं सूत्रं वर्तते संहितामिति। अत्र संहिता विषये तत्र अनेकानि कार्याणि अत्र कथितानि सन्ति। एतस्य संहितायाम् इति सूत्रस्य अधिकारी यत् प्रथमं सूत्रं वर्तते तत्र वर्तते करणे लक्षणस्याविष्टाष्ट पञ्चमणि भिन्न छिन्न छिद्र स्रुव स्वस्तिकस्य इति सूत्रमस्ति। अनन्तरं तावत् अङ्गस्य इत्यधिकारः, यत्र अङ्गस्य यानि कार्याणि भवन्ति तद्विषये एतत् सूत्रं वर्तते। पश्चात् तत्र अनन्तरं तावत् असिद्धवदत्राभात् इत्यस्य अधिकारः वर्तते। एतत् सूत्रं तावत् षष्ठाध्यायस्य चतुर्थपादस्य 22तमं सूत्रं वर्तते। अनन्तरम् आर्धातुके इत्यस्य अधिकारः वर्तते, यच्च 46तमं सूत्रं वर्तते। अनन्तरं तावत् अत्र अधिकारसूत्रविषये यदा चिन्तयामस्तावत् तदा
अग्रे तत्र भस्य इत्यस्य अधिकारः वर्तते, यत्र भसंज्ञोद्देश्यकं निमित्तकं च कार्यम् अत्र प्रवर्तते। एवमेव अत्र कार्याणि अत्र कथितानि सन्ति। अंगस्य इति सूत्रस्य अधिकारः षष्ठाध्यायस्य चतुर्थपादस्य पूर्तिपर्यन्तं वर्तते। तो एवं रूपेण सूत्राणां तत्तत् अधिकारसूत्राणां विषये व्यवस्था वर्तते षष्ठाध्याये। महाभाष्ये तावत् प्रथमं सूत्रं यथा एतत् षष्ठाध्यायस्य वर्तते एकाचिद्वै प्रथमस्य, एतद्विषये पूर्वं काशिकादृष्ट्या वयं विचारं कुर्मः, अनन्तरं तावत् महाभाष्यदृष्ट्या विचारः भवति। काशिकाकारः एतस्य सूत्रस्य विषये विचारं कुर्वन् प्रतिपादयति यत् अधिकारोऽयम्, अत्र अधिकारविषये यत् चिन्तनमस्ति तत्र त्रीणि पदानि अत्र सूत्रे सन्ति। एकाचः इति, द्वे इति, प्रथमस्य इति च। एतेषां त्रयाणामपि पदानाम् अधिकारः वर्तते। अतएव अत्र काशिकाकारः कथयति एकाच इति च, द्वे इति च, प्रथमस्य इति च, तृतीयम् अधिकृतं वेदितव्यम्। प्रश्नः भवति अत्र एतस्य अधिकारः कियत् सूत्रपर्यन्तं वर्तते इत्यपि तावत् विवेचनीयमस्ति। काशिकाकारः कथयति इतः उत्तरं यद् वक्ष्यामः प्राक् संप्रसारण विधानात् तत्र एकाचः प्रथमस्य द्वे भवतः इत्येवं वेदितव्यम्। अर्थात संप्रसारण कार्यात् प्राक् यानि सूत्राणि सन्ति तानि सर्वाणि द्वित्वं विदधति। यतो हि तत्र तेषु सूत्रेषु एकाचः प्रथमस्य द्वे भवतः इत्येवं तत्र पदसमूहं तत्र सम्बध्यते। अतएव उत्तम इत्येव वेदितव्यम्। वक्ष्यति तावत् लिट् धातोरनभ्यासस्य इति सूत्रं वर्तते। यह सूत्रं द्वित्वविधायकं वर्तते। तत्र धातोः अवयवस्य अनभ्यासस्य प्रथमस्य एकाचः द्वे भवतः इति तस्य सूत्रस्य अर्थः भवति एतत् सूत्रम् अधिकारत्वेन पदत्रयम् आदाय तत्र प्रयोगः कथितः वर्तते। यथा जाजागार, पपाच, इयाय आर। जाग्रनिद्रा क्षयो धातोः इत्यस्य लिट् लकारे जजागार इति रूपं भवति। तत्र एकाचः भवति जा इति, तत् एकाचः प्रथम एकाच भवति जा तस्य द्वित्वं भवति। एवं पच धातोः एकाच समुदायः पच इति भवति इति तस्य द्वित्वे कृते पपाच इति रूपं भवति। इण् धातोः केवलम् इत्येव शिष्यते। व्यवदेशवद् भावेन तस्य समूहमादाय तत्र एकाचत्वं स्थाप्यते इत्यत्र तस्य इत्यस्य द्वित्वं भवति। एवं ऋगतौ धातुः भवति, तस्यापि तत्र विविदेशभावेन तस्य समूहमादाय तत् एकाचत्वं ज्ञात्वा तस्य द्वित्वे सति आर् इति रूपं भवति। तो एवं तत्र चिन्तितमस्ति। अत्र एकाचितिकः समासः बहुव्रीहि वा वर्तते अथवा कर्मधारयः वर्तते। एकः अच यस्मिन् समुदाये असौ समुदायः एकाच इति बहुव्रीहि समासो वा, अथवा एकश्चासौ अच इति एकाच इत्येवं रूपेण अत्र कर्मधारमादाय तत्पुरुष समासो वा, कीदृशः समासः अत्र स्वीकरणीयः इति प्रश्नः उदेति। उच्यते अत्र बहुव्रीहि समासः एकः अच यस्य सः एकाच अयम् एकाच इत्यूपेण अवयवेन विग्रहः भवति। तत्र समुदायः समासार्थः भवति। तेन यत् तत्र
यह तत्र यत्र तावत् व्यञ्जनवर्णाः अधिकाः अपि भवन्तु नाम किन्तु अच् एक एव यत्र वर्तते एवं भूतः समुदायः एकाच् भवति यथा पच् इत्यत्र अत्र पकारः अकारः चकार इति वर्णत्रयम् तत्र अकारः एव एकः अच् तत्र वर्तते पकारः चकारः इति व्यञ्जनवर्णद्वयं वर्तते फलतः अत्र एका समुदायः पच् इति भवति तस्य द्वितीये सति पपाच् इति रूपं जायते किन्तु जाग्रनिद्राक्षय इत्यत्र तावत् अत्र जकारः आकारः गकारः ऋकारः इति चत्वारः वर्णाः अत्र सन्ति तत्र द्वौ वर्णौ अत्र अज् वर्णौ भवतः अतः अत्र एकाच्त्वेन जाग्रि इति समुदायस्य ग्रहणं न भवति अतः प्रथमस्य एकाचः जा इत्यस्य ग्रहणं भवति केवलं जा मात्रस्य तत्र सम्पूर्ण जाग्रि इत्यस्य द्वित्वं न भवति इति चिन्तितमस्ति किन्तु इणगतौ इति धातुः ऋगतौ इति धातुः अत्र केवलम् इ मात्रं रि मात्रम् अत्र स्वरूपं वर्तते अनयोः धातवोः तर्हि अत्र एकास्त्वं कथं संघटेत इति कृत्वा अत्र विविधेषोद्भावेन तस्य समूहं परिकल्प्य अत्र एकाच् इ इति भवति रि इति भवति तस्य द्वित्वाधिकार्ये सति इयाय आर् इति रूपं जायते तो एवम् अत्र समुदायस्य परिकल्पना वर्तते तदेव तत्र समुदाय समासार्थः इत्युक्तं वर्तते अन्यतरश्च समुदाये अवयवः भवति साचकस्यैव दुर्वचनं भवति साचकस्य समुदायस्य तत्र भवति एवं च पचि इत्यस्य येनैव अचा समुदायः एकाच् तेनैव तद् अवयः अच्छब्दः पशब्दश्च इति वर्तते तत्र पृथग् अवयवः एकाचः न द्विरुच्यते किं तर्हि समुदायस्यैव एकाचः द्वित्वं भवति इति तत्र चिन्तितं वर्तते तथा च सकृच्छास्त्र प्रवृत्त्या सावयवः समुदायः अत्र बहुव्रीहि समासस्य संकारणात् समुदायः अनुगृह्यते तो वाच् इत्यत्र प्रथमत्वं विविधेषोद्भावात् यद्यपि इति भवितुमर्हति तथापि अत्र समुदायमादाय तथा परिकल्पते ससहाये विविधेषु असहाये विविधेषोद्भावः न तु ससहाये अतः पच् इत्यत्र ससहाये सम्पूर्ण पच् इत्यस्य ग्रहणं भवति तेन द्वितीये सति पपाच इति रूपं सिद्ध्यति किन्तु इणगतौ ऋगतौ इत्यत्र तु विविधेषोद्भावादेव तत्र समुदायस्य भवति अतएव अत्र काशिकाकारः प्रतिव्यादि इयाय आर् इत्यत्र एकास्त्वमपि विविधेषवद्भावादेव इत्येव रूपेण प्रतिपादितवान् अत्र प्रश्नः भवति द्वितीयस्य किं तात्पर्यं द्वित्वं नाम किम् द्विरुच्चारणं वा द्वित्वं द्विप्रयोगो वा द्वित्वं यतोहि अत्र रूपद्वयं प्राप्नोति द्विरुच्चारणमपि भवितुमर्हति द्विप्रयोगो भवितुमर्हति अच्युतते द्विप्रयोगश्च द्विर्वचनम् इदम् तत्र वर्तते द्विप्रयोग द्विर्वचनम् अत्र वर्तते आवृत्ति संख्या ही द्वे इति आवृत्ति संख्या द्वे इति विधीयते अर्थात भारद्वयं तस्य आवृत्ति भवति तेन स एव शब्दः द्विः उच्चार्यते द्विरुच्चार्यते द्विप्रयोगः तत्र क्रियते न च शब्दान्तरं तस्य स्थाने विधीयते अत्र एवं नास्ति तत्र एकस्य पच इत्यस्थाने द्वितीये सति पच पच इति रूपद्वयं विधीयते एवं नास्ति खलु अपितु पच इत्यस्यैव द्विरुच्चारणं तत्र क्रियते न शब्दान्तरं तस्य स्थाने विधीयते तो एवं रूपेण एतस्य व्याख्यानं काशिकाकारेण सम्यक्तया विहितमस्ति अधुना वयं विचारयामः यत् एतस्मिन् भाष्यग्रन्थे कीदृशः विचारः अत्र आयातः एतस्मिन् सूत्रविषये तदा उच्यते अत्र प्रश्नः स एव प्रश्नः अत्रापि समागतः एतस्मिन् अपि विषये एकाच् इति किमयं बहुव्रीहिः एकः अच् यस्मिन् स एकाच् एकाचः इति आहुषि तत्पुरुषः अयं समानाधिकरणः एकः अच् एकाच् एकाच इति किमस्ति तावत् प्रश्नः भवति कथमिति तत्र प्रश्नः कथम् एवं भूतः जातः
एतद् विषये कैयटः किञ्चित् वक्ति। कैयटः कथयति निर्देशस्य समानत्वात् भिन्नार्थत्वाच्च एकवचन निर्देशाच्च द्वयोः युगपद आश्रयितुम् अशक्यत्वात् हलादिः शेषः इत्यादेः बहुव्रीहिलिङ्गस्य दर्शनात् दीर्घ इणः किति तत्पुरुषलिङ्गोपलम्भात् स्वरस्य दुरवधारणत्वात् एक श्रुत्या वा सूत्रपाठात् स्वरान्निश्चयाभावात् प्रश्नः। किं कैयटस्य तात्पर्यं वर्तते तस्य विषये तावत् विचारणीयमस्ति। निर्देशस्य समानत्वात्, निर्देशः यः वर्तते एकाचः, तो एकाचः इत्यत्र बहुव्रीहि समासः अपि भवितुमर्हति, तत्पुरुष समासोऽपि भवितुमर्हति, अतः समानत्वे निर्देशः तस्य किमपि नास्ति। तथापि एकवचनत्वे निर्देशः वर्तते। एकश्चासौ अचिति वा भवतु, एकः अच यस्य इत्या वा भवतु, एकाचः इति तत्र एकवचनत्वे निर्देशः वर्तते। द्वयोः युगपत् आश्रयितुम् अशक्यत्वात्, द्वयोः यदा द्वित्वं भवति तदा द्वयोः एकत्र तथा आश्रयणं न कर्तुं शक्यते। एवमेव कथमिति हलादिः शेषः इत्यादि बहुव्रीहिलिङ्गस्य दर्शनात् अत्र हल आदिः, तो आदिश्चासौ हलि इति एव नास्ति किल। तत्र हल आदिः यस्य, हल आदिः यस्य समुदायस्य स हलादिः, अत्र बहुव्रीहि समासः दृश्यते। एवमेव दीर्घ इणः किति इति तत्पुरुषोपलिङ्गात्, दीर्घ इणः, इणः दीर्घः भवति एवं रूपेण विद्यते। स्वरस्य दुरवधारणत्वात् एक श्रुत्या वा सूत्रपाठात्, अर्थात एकाच पदे बहुव्रीहो पूर्वपदस्य प्रकृति स्वरत्वे एक शब्दस्य अन्तोदात्तत्वे एकाच उपदेशोनुदात्तः इति ककाराकारात् एव उदात्तः अत्र स्यात्। तत्पुरुष पक्षेपि अन्तस्य उदात्तत्वे तत्र ककारस्य अकारः एव उदात्तः स्यात्, अर्थात बहुव्रीहि समय स्वरेणापि तस्य निर्धारणं कर्तुं शक्यते। बहुव्रीहिर्वा विद्यते तत्पुरुषो वा विद्यते। यतोहि एकाचिति समुदाये बहुव्रीहौ सत्यामपि ककार घटकः आकारः अत्र उदात्तः भवति। एवं समासान्तो दात्ते तत्पुरुषे सत्यपि एकाचित्यत्र का घटकः आकारः उदात्तः भवति। तेन समासेनापि तत्र तथा ज्ञानं न कर्तुं शक्यते। अत्र अन्तोदात्त वा पूर्वप्रकृति स्वरो वा विद्यते इति निश्चयाभावात् तत्र कथितं वर्तते स्वरान्निश्चयाभावात्। अतएव अत्र प्रश्नः वर्तते कः समासः। बहुव्रीहि तत्पुरुषो विग्रह प्रदर्शनं विरुद्धार्थ प्रतिपादनार्थम्। अत्र यत् एकाचः अस्, एकः अच् यस्मिन्, अथवा एकः चासौ अच्, एवं रूपेण यद् विग्रह प्रदर्शनं वर्तते तत्र यतोहि तत्पुरुषे सति भिन्नः अर्थः भवति, बहुव्रीहौ सति तत्र बहुव्रीहौ सत्यां तत्र भिन्नः अर्थः भवति इति कृत्वा अत्र विरुद्धार्थ प्रतिपादनं भवति। अतएव तत्र प्रदर्शनं वर्तते। न संज्ञा भेद मात्रात् दोषः, किन्तु विरुद्धार्थ प्रतिपादनात् तत्र दोषः वर्तते इति धिया अत्र प्रश्नः वर्तते। एकाचिति किमं बहुव्रीहिः, एकाचः अस्य यस्मिन् स एकाचः इति, अथवा आहोषित तत्पुरुषोऽयं समानाधिकरण। समानाधिकरण तत्पुरुष इत्युक्ते तत्र कर्मधारय समासः इत्यर्थः। एकः अच्, एकश्चासौ अच् इति एकाच्, तस्य एकाचः इति रूपेण। अत्र प्रश्नः भवतु नाम अत्र बहुव्रीहिः एव, यतोहि प्रथमः विकल्पः बहुव्रीहेः दत्तः वर्तते, द्वितीयः विकल्पः तत्र कर्मधारे समासस्य वर्तते। तर्हि बहुव्रीहि समासः चेत् समाश्रितः स्यात्, तर्हि कः दोषः? तदा उच्यते
यदि बहुव्रीहि सिद्धं पपाच पपाठ इति यदा बहुव्रीहि समासः भवति तत्र पपाच इति पपाठ इत्यस्य सिद्धिर्स्यात् कथं पच इति पठि लिट्लकारे अत्र किं भवति एकः अच यस्य समुदाय स एकाच अत्र एकाच भवति अत्र पच इति एवं रूपेण एतस्य तथा सिद्धिर्भवति किंतु याय आर् इत्यस्य सिद्धिः न स्यात् तो ई मात्रं धातुः री मात्रं धातुः अनयोः सिद्धिः न भवितुमर्हति अतः अत्रैव भूतः प्रश्नः अद्य अत्रैव विरम्यते श्वः पुनः एतस्मिन् विषये मुख्यतया विचारः भविता सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारत।